रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेताल वेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धियोगं नतजनहृदयम् आर्यपूज्यार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आद्यन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि हम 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमं हम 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हम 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 हंस हंसं सकलदिशयसं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेताल वेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं
इम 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 इंद्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्य लाभम् इम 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 सिद्धियोगं नतजनसदयम् आर्यपूज्यार्चिताङ्गम् इम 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इम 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि हम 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमं हम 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हम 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 हंस हंसं सकलदिशयसं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि इम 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 इंद्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्य लाभम् इम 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 सिद्धियोगं नतजनसदयम् आर्यपूज्यार्चिताङ्गम् इम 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इम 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि
हम हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमं हम अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हम हंसं सकलदिशयसं रामदूतं नमामि। रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाशं खं कल्पवृक्षं मणिमयमुकुटं माया स्वरूपं खं कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्य लाभम् इं सिद्धियोगं नतजनहृदयम् आर्यपूज्यार्चिताङ्गम् इं सिंहनादम् अमृतकरतलम् आद्यन्त्यप्रकाशम् इं चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं सं सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं सं सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं सावधानं सकलदिशयसं रामदूतं नमामि। हम हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमं हम अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हम हंसं सकलदिशयसं रामदूतं नमामि। रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं राक्षसान्तं सकलदिशयसं
रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं। खं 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 खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाशम्। खं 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 कल्पवृक्षं मणिमयमुकुटं माया स्वरूपम्। खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्य लाभम्। इं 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 सिद्धियोगं नतजनहृदयम् आर्यपूज्यार्चिताङ्गम्। इं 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 सिंहनादम् अमृतकरतलम् आद्यन्त्यप्रकाशम्। इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं। सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं। सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं। सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम्। हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमम्। हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालम्। हं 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 हंस हंसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं। रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं। रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं। रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं। खं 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 खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाशम्। खं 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 कल्पवृक्षं मणिमयमुकुटं माया स्वरूपम्। खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्य लाभम्। इं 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 सिद्धियोगं नतजनहृदयम् आर्यपूज्यार्चिताङ्गम्। इं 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 सिंहनादम् अमृतकरतलम् आद्यन्त्यप्रकाशम्। इं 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 चित्स्वरूपं
सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हम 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमं हम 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हम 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 हंस हंसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालवेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धियोगं नतजनहृदयम् आर्यपूज्यार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आद्यन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हम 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमं हम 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हम
हंस हंसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं माया स्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्य लाभम् इं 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 सिद्धियोगं नतजनहृदयम् आर्यपूज्यार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आद्यन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हम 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमं हम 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हम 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 हंस हंसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं माया स्वरूपं
खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्य लाभम्। इं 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 सिद्धियोगं नतजनथदयम् आर्यपूज्यार्चिताङ्गम्। इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम्। इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं। सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं। सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं। सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं। हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमं। हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं। हं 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 हंस हंसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं। रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं। रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं। रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं। खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशम्। खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं। खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्य लाभम्। इं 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 सिद्धियोगं नतजनथदयम् आर्यपूज्यार्चिताङ्गम्। इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम्। इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं। सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं। सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं।
सं सावधानं सकलदिशयसं रामदूतं नमामि। हम हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमं हम अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हम हंसं सकलदिशयसं रामदूतं नमामि। रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं खड्गहस्तं विषज्वरहरणं वेदाङ्गदीपं खं खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाशं खं कल्पवृक्षं मणिमयमुकुटं माया स्वरूपं खं कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्य लाभं इं सिद्धियोगं नतजनहृदयं आर्यपूज्यार्चिताङ्गम् इं सिंहनादम् अमृतकरतलम् आद्यन्त्यप्रकाशम् इं चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं साक्षिभूतं विकसितवदनं पिङ्गलाख्यं सुराख्यं सं सत्यगीतं सकलमुनिनुतं शास्त्रसम्पादकरीयं सं सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं सावधानं सकलदिशयसं रामदूतं नमामि। हम हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं अन्तरात्मं रविशशिनयनं रम्यगम्भीरा भीमं हम अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हम हंसं सकलदिशयसं रामदूतं नमामि।